जय श्रीमन्नारायण। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अथ पंचदशोऽध्यायः। श्रीशुक उवाच। भरतस्यात्मजः सुमतिर्नाम भीतो यमुहबाव। केचित् पाखण्डिन ऋषभपदवीम् अनुवर्तमानं चानार्या अवेदसमाम्नातां देवतां स्वमनीषया पापीयस्या कलौ कल्पयिष्यन्ति। तस्मात् वृद्धसेनायां देवताजिन्नाम पुत्रोऽभवत्। अथा सूर्यां तत्तनयो देवद्युम्नस्ततो धेनुमत्यां सुतः परमेष्टि तस्य सुवर्चलायां प्रतीह उपजातः। या आत्मविद्याम् आख्याय स्वयं संशुद्धो महापुरुषम् अनुसस्मार। प्रतीहात् सुवर्चलायां प्रतिहर्त्रादयस्त्रय आसन्। इज्याकोविदाः सूनवः प्रतिहर्तुस्तुत्याम् अजभूमानौ अजनिषातां। भूम्न ऋषिकुल्यायाम् उद्गीतस्ततः प्रस्तावो देवकुल्यायां प्रस्तावात् नियुत्सायां हृदयज आसीद्। विभुर्विभोरत्यां च पृथुषेणस्तस्मात् नक्त आकूत्यां जज्ञे नक्ताद् धृतिपुत्रो गयो राजर्षिप्रवर उदारस्रव अजायत। साक्षात् भगवतो विष्णोर्जगद्रिरक्षिषया गृहीतसत्त्वस्य कलात्मवत्वादिलक्षणेन महापुरुषतां प्राप्तः। स वै स्वधर्मेण प्रजापालन पोषण प्रीणन उपलालन अनुशासनलक्षणेन इत्यादिना च भगवती महापुरुषे परावरे ब्रह्मणि सर्वात्मनार्पितपरमार्थलक्षणेन ब्रह्मविच्चरणानुसेवया आपादितभगवद्भक्तियोगेन चाभीक्ष्णसः परिभावितातिशुद्धमतिरुपरतानात्म्य आत्मनि स्वयमुपलभ्यमान ब्रह्मात्मानुभवोऽपि निरभिमान एवावनिमजुगुपत्। तस्येमां गाथां पाण्डवेय पुराविद उपगायन्ति। गयं नृपः कः प्रतियाति कर्मभिर्यज्वाभिमानी बहुविद्धर्मगोप्ता। समागतः श्रीसदसस्पतिः सतां सत्सेवकोऽन्यो भगवत्कलामृते। यमभ्यसिञ्चन् परया मुदा सती सत्याशिषो दक्षकन्याः सरिद्भिः। यस्य प्रजानां दुदुहे धराशिषो निराशिषो गुणवत्स स्नुतोधाः। छन्दांस्य कामस्य च यस्य कामान् दुदुहुराजह्रुरथो बलिं नृपाः। प्रत्यञ्चिता युधि धर्मेण विप्रा यदाशिषां षष्ठमं सम्परेत्य। यस्याध्वरे भगवानध्वरात्मा मघो निमाद्यत्युरुसोमपीठे। श्रद्धा विशुद्धाचलभक्तियोगसमर्पितेज्याफलमाजहार। यत्प्रीणनाद् बर्हिषि देवतिर्यं मनुष्यवीरुतृणमाविरिञ्चात्। प्रीयेत सद्यः सह विश्वजीवः प्रीतः स्वयं प्रीतिमगाद्गयस्य। गयाद्गयन्त्यां चित्ररथः सुगतिरवरोधन इति त्रयः पुत्रा बभूवुः। चित्ररथाद् ऊर्णायां सम्राट् अजनिष्ठः। तत उत्कलायां मरीचिर्बिन्दुमत्यां बिन्दुमान् उदपद्यत। तस्मात् सरघायां मधुर्नामाभवन् मधोः सुमनसि वीरव्रतस्ततो भोजायां मन्थुप्रमन्थु जज्ञाते। मन्थोः सत्यायां भौवनस्ततो दूषणायां तुष्टाजनिष्ठ। तुष्टुर्विरोचनायां विरजो विरजस्य शतजित् प्रवरं पुत्रशतं कन्या च विसूच्यां किल जातम्। तत्रायं श्लोकः। प्रयव्रतं वंशमिमं विरजश्चरमोद्भवः अकरोदत्यलं कीर्त्या विष्णुः सुरगणं यथा। हरिः ओं तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे प्रियव्रतवंशानुकीर्तनं नाम पञ्चदशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण
वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति श्री कृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ षोडशोऽध्यायः। राजोवाच उक्तस्त्वया भूमण्डलायाम विशेषो यावदादित्यस्तपति यत्र चासो ज्योतिषां गणैश्चन्द्रमा वा सह दृश्यते तत्रापि प्रियव्रतरथचरणपरिखातैः सप्तभिः सप्तसिन्धव उपक्लृप्ता यत एतस्याः सप्तद्वीपविशेषविकल्पस्त्वया भगवन् खलु सूचित एतदेवाखिलमहं मानतो लक्षणतश्च सर्वं विजिज्ञासामि। भगवतो गुणमये स्थूलरूप आवेशितं मनो ह्यगुणेऽपि सूक्ष्मतम आत्मज्योतिषि परे ब्रह्मणि भगवति वासुदेवाख्ये क्षममावेशितुं तदुहैतद्गुरोर्हस्यनुवर्णयितुमिति। ऋषिरुवाच न वै महाराज भगवतो माया गुणविभूतेः काष्ठां मनसा वचसा वादिगन्तुमलं विबुधायुषापि पुरुषस्तस्मात् प्राधान्येनैव भूगोलकविशेषं नाम रूपमानलक्षणतो व्याख्यास्यामः। यो वायं द्वीपः कुवलयकमलकोशाभ्यन्तरकोशो नियुतयोजनविशालः समवर्तुलो यथा पुष्करपत्रम् यस्मिन्नववर्षाणि नवयोजनसहस्रायामानि अष्टभिर्मर्यादागिरिभिः सुविभक्तानि भवन्ति। येषां मध्ये इलावृतं नाम आभ्यन्तरवर्षं यस्य नाभ्याम् अवस्थितः सर्वतः सौवर्णः कुलगिरिराजो मेरुः द्वीपायामसमुन्नाः कर्णिकाभूत कुवलयकमलस्य मूर्धनि 32,000 मूले 16,000 तावतान्तर्भूम्यां प्रविष्टः। उत्तरोत्तरेणीलावृतं नीलश्वेतशृङ्गवानिति त्रयो रम्यकहिरणमयकुरूणां वर्षाणां मर्यादागिरयः प्रागायता उभयत क्षारोदावधयो 2,000 पृथव एकैकशः पूर्वस्माद् उत्तरो दशांशाधिकांशेन दैर्घ्य एव ह्रसन्ति। एवं दक्षिणेन इलावृतं निषदो हेमकूटो हिमालय इति प्रागायता यथा नीलादयो युतयोजनोत्सेदा हरिवर्ष किं पुरुषभारतानां यथा संख्यं तथैव इलावृतम् अपरेण पूर्वेण च माल्यवद् गन्धमादनाबानीलनिषधायतौ 2,000 पप्रथतुः केतुमालभद्राश्वयोः सीमानं विदधाते। मन्दरो मेरुमन्दरः सुपार्श्वः कुमुद इति अयुतयोजनविस्तारोन्नाः मेरोश्चतुर्दिशमवष्टम्बगिरय उपक्लृप्ताः। चतुर्षु एतेषु च्यूतजम्बुकदम्बन्यग्रोधाश्चत्वारः पादपप्रवराः पर्वतकेतव इवादिसहस्रयोजनोन्नाहास्तावत् विटपविततयः शतयोजनपरिणाः। रदाश्चत्वारः पयोमद्भिक्षुरसमृष्टजला यदुपस्पर्शिन उपदेवगणा योगैश्वर्याणि स्वाभाविकानि भरतर्षभ धारयन्ति। देवोद्यानानि च भवन्ति चत्वारि नन्दनं चैत्ररथं वैभ्राजकं सर्वतो भद्रमिति। येषु अमरपरिवृढा सह सुरललना ललाम यूथपतय उपदेवगणैरुपगीयमानमहिमानः किल विहरन्ति। मन्दरोत्सङ्ग 11,000 गिरिशिखरस्थूलानि फलानि अमृतकल्पानि पतन्ति। तेषां विशीर्यमाणानाम् अतिमधुरसुरभिसुगन्धिबहुलारुणरसोदेनारुणोदा नाम नदी मन्दरगिरिशिखरान्निपतन्ति पूर्वेण इलावृतम् उपप्लावयति। यदुपजोषणात् भवान्याः अनुचरीणां पुण्यजनवधूनाम् अवयवस्पर्शसुगन्धवातो 10 योजनं समन्ताद् अनुवासयति। एवं जम्बूफलानाम् अत्युच्चनिपातविशीर्णानाम् अनस्तिप्रायाणाम् इवकायनिभानां रसेन जम्बूनाम नदी मेरुमन्दरशिखरात् अयुतयोजनात् अवनितले निपतन्ति दक्षिणेनात्मानं यावद् इलावृतम् उपस्यन्दयति तावद् उभयोरपि रोधशौर्या मृत्तिका तद्रसेनानुविद्यमाना वायुर्कसंयोगविपाकेन सदामरलोकाभरणं जाम्बूनदं नाम सुवर्णं भवति। यदुहबाबविबुधादयः सह युवतिभिर्मुकुटकटककटिसूत्राद्याभरणरूपेण खलु धारयन्ति। यस्तु महाकदम्बसुपार्श्वनिरूढो यास्तस्य कोटरेभ्यो विनिश्रिताः पञ्चायामपरिणाहाः पञ्चमधुधाराः
सुपार्श्वशिखरात् पतन्त्योपरेणात्मानमिलावृतमनुमोदयन्ति या ह्युपयुञ्जानानां मुखनिर्वासितो वायुः समन्तात् शतयोजनम् अनुवासयति एवं कुमुदनिरूढो यः शतवल्सो नाम वटस्तस्य स्कन्धेभ्यो निचीनाः पयोदधि मधुघृतगुणान्नाद्यम्बरशय्यासनाभरणादयः सर्व एव कामदुघा नदाः कुमुदाग्रात् पतन्तस्तम् उत्तरेण इलावृतम् उपयोजयन्ति यानुपजुषाणानां न कदाचिदपि प्रजानां बलिफलितक्लमस्वेददौर्गन्ध्य जरामय मृत्युशीतोष्णवैवर्ण्योपसर्गादयः तापविशेषा भवन्ति यावज्जीवं सुखं निरतिशयमेव कुरङ्गकुररकुसुम्बवैकङ्कत्रिकूटशिशिरपतङ्गरुचकनिषध सिनीवासकपिलशङ्खवैदुर्यजारुदि हंसर्षभ नागकालञ्जरनारदादयो विंशतिगिरयो मेरोः कर्णिकाया इव केसरभूतमूलदेशे परित उपक्लिप्ताः जठरदेवकूटौ मेरुं पूर्वेण 18 योजनसहस्रमुदगायतौ 200 पृथुतुङ्गौ भवतः एवं अपरेण पवनपारियात्रौ दक्षिणेन कैलासकरवीरौ प्रागायतौ एवं उत्तरतस्त्रिशृङ्गमकरावष्टभिरेतैः परिस्त्रितोऽग्निरिव परितश्चकास्ति काञ्चनगिरिः मेरोर्मूर्धनि भगवता आत्मयोनिर्मध्यत उपक्लिप्तां पुरीम् अयुतयोजनसाहस्रीं समचतुरस्रां सातकौम्भीं वदन्ति तामनुपरितो लोकपालानाम् अष्टानां यथादिशं यथारूपं तुरीयमानेन पुरोष्टावुपक्लिप्ताः। हरिः ओं तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णनं नाम षोडशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ॐ नमो भगवते वासुदेवाय। अथ सप्तदशोऽध्यायः। श्रीशुक उवाच तत्र भगवतः साक्षाद् यज्ञलिङ्गस्य विष्णोर्विक्रमतो वामपादाङ्गुष्ठनखनिर्विन्नोर्ध्वाण्डकटाः विवरेणान्तः प्रविष्टा। या बाह्यजलधारा तच्चरणपङ्कजा वने जनारुणकिञ्जल्कूपरञ्जिताखिलजगदघमलापहोपस्पर्शनामला साक्षात् भगवत्पदीत्यनुपलक्षितवचो विधीयमानाति महता कालेन युगसहस्रोपलक्षणेन दिवो मूर्धन्यवततार यत्तद्विष्णुपदमाहुः। यत्र हवाववीरव्रत औत्तानपादिः परमभागवतः अस्मत्कुलदेवताचरणारविन्दोदकमिति यामनुसवनमुत्कृष्यमाण भगवद्भक्तियोगेन दृढं क्लिद्यमानान्तर्हृदय औत्कण्ठ्यविवसा मीलितलोचनयुगलकुड्मलविगलितामलबाष्पकलया विव्यज्यमानरोमपुलककुलकोऽधुनापि परमादरेण शिरसा बिभर्ति। ततः सप्तऋषयस्तत्प्रभावा विज्ञा यां ननु तपसात्यन्तिकी सिद्धिरेतावती भगवती सर्वात्मनि वासुदेवे अनुपरतभक्तियोगलाभे नैवोपेक्षितान्यार्थात्मगतयो मुक्तिमिवागता मोक्षव इति सबहुमानमद्यापि जटाजूटैरुद्वहन्ति। ततोऽनेकसहस्रकोटिविमानानीकसङ्कुलदेवयानेनावतरन्ति इन्दुमण्डलम् आवार्य ब्रह्मसदने निपतति। तत्र चतुर्धा विद्यमाना चतुर्भिर्नामभिश्चतुर्दिशमभिस्पन्दन्ति। नदनदीपतिमेवाभिनिविशति शीतालकनन्दा चक्षुर्भद्रेति। सीता तु ब्रह्मसदनात् केसराचलादिगिरिशिखरेभ्यो धोधः प्रस्रवन्ति।
गन्धमादनमूर्धसु पतित्वान्तरेण भद्रास्ववर्षं प्राच्यां दिशि क्षारसमुद्रम् अभिप्रविशति। एवं माल्यवच्छिखरान् निस्पतन्ति ततोऽनुपरतवेगा केतुमालमभिचक्षुः प्रतीच्यां दिशि सरित्पतिं प्रविशति। भद्रा चोत्तरतो मेरुशिरसो निपतिता गिरिशिखरात् गिरिशिखरमतिहाय शृङ्गवतः शृङ्गात् अवस्यन्दमाना उत्तरांस्तु कुरुनभित उदीच्यां दिशि जलधिमभिप्रविशति। तथैवालकनन्दा दक्षिणेन ब्रह्मसदनात् बहूनि गिरिकूटानि अतिक्रम्य हेमकूटात् हैमकूटानि अतिरवसतररंहसा लुठयन्ती भारतमभिवर्षं दक्षिणस्यां दिशि जलधिमभिप्रविशति। यस्यां स्नानार्थं चागच्छतः पुंसः पदे पदे अश्वमेध राजसूयादीनां फलं न दुर्लभमिति। अन्ये च नदा नद्यश्च वर्षे वर्षे सन्ति बहुशो मेर्वादिगिरिदुहितरः शतशः। तत्रापि भारतमेव वर्षं कर्मक्षेत्रम् अन्यानि 8 वर्षाणि स्वर्गिणां पुण्यशेषोपभोगस्थानानि भौमानि स्वर्गपदानि व्यपदिशन्ति। येषु पुरुषाणाम् अयुतपुरुषायुर्वर्षाणां देवकल्पानां नागायुतप्राणानां वज्रसंहरण बलवयोमोदप्रमुदित महासौरतमिथुनव्यवायापवर्गवर्षधृतैकगर्भकलत्राणां तत्र तु त्रेतायुगसमः कालो वर्तते। यत्र देवपतयः स्वैः स्वैर्गणनायकैर्विहितमहार्हणाः सर्वर्तुकुसुमस्तबकफलकिसलयश्रिया आनम्यमानविटपलता विटपिभिः उपसुम्बमानरुचिरकाननाश्रमायतनवर्षगिरिद्रोणीषु तथा चामलजलाशयेषु विकच विविध नववनरुहा मोद मुदितराजहंसजलकुक्कुटकारण्डवसारसचक्रवाकादिभिः मधुकरनिकराकृतिभिः उपकूजितेषु जलक्रीडादिभिर्विचित्रविनोदैः सुललितसुरसुन्दरीणां कामकलिलविलासहासलीलावलोकाकृष्टमनोदृष्टयः स्वैरं विहरन्ति। नवस्वपि वर्षेषु भगवान् नारायणो महापुरुषः पुरुषाणां तदनुग्रहायात्मतत्त्वव्यूहेन आत्मनाद्यापि सन्निधीयते। इलावृते तु भगवान् भव एक एव पुमान् न ह्यन्यस्तत्रापरो निर्विशति। भवान्याः शापनिमित्तज्ञो यत्प्रवेक्षतः स्त्रीभावस्तत्पश्चात् वक्ष्यामि। भवानीनाथैः स्त्रीगणार्बुदसहस्रैरवरुध्यमानो भगवतश्चतुर्मूर्तेर्महापुरुषस्य तुरीयां तामसीं मूर्तिं प्रकृतिमात्मनः सङ्कर्षणसंज्ञाम् आत्मसमाधिरूपेण सन्निधाप्य एतद् अभिगृह्णन् भव उपधावति। श्रीभगवानुवाच ॐ नमो भगवते महापुरुषाय सर्वगुणसङ्ख्यायनाय अनन्ताय अव्यक्ताय नमः इति। भजे भजन्यारणपादपङ्कजं भगस्य कृष्णस्य परम्परायणं भक्तेष्वलं भावितभूतभावनं भवापहं त्वा भवभावमीश्वरं न यस्य मायागुणचित्तवृत्तिभिर्निरीक्षतो ह्यन्वपि दृष्टिरज्यते। ईशे यथा नोजितमन्युरंहसां कस्तं न मन्येत जिगीषुरात्मनः। असदृशो यः प्रतिभाति मायया क्षीवेव मध्वासवताम्रलोचनः। न नागबद्धोर्हण ईशिरे ह्रिया यत्पादयोः स्पर्शनधर्षितेन्द्रियाः। यमाहुरस्य स्थितिजन्मसंयमं त्रिभिर्विहीनं यमनन्तमृषयः। न वेदसिद्धार्थमिव क्वचित् स्थितं भूमण्डलं मूर्धसहस्रधामसु। यस्याद्यासीद् गुणविग्रहो महान् विज्ञानधिष्ण्यो भगवान् अजः किल। यत् सम्भवोऽहं त्रिवृता स्वतेजसा वैकारिकं तामसमैन्द्रियं सृजे। एते वयं यस्य वशे महात्मना स्थिताः शकुन्ता इव सूत्रयन्त्रिताः। महानहं वैकृततामसेन्द्रियाः सृजाम सर्वे यदनुग्रहादिदम्। यन्निर्मितां कर्ह्यपि कर्मपर्वणीं मायां जनोऽयं गुणसर्गमोहितः। न वेदनिस्तारणयोगमञ्जसा तस्मै नमस्ते विलयोदयात्मने।
हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे सप्तदशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओम नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्री कृष्ण गोविंद हरे मुरारे, हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथाष्टादशोऽध्यायः। श्रीशुक उवाच। तथा च भद्रश्रवा नाम धर्मसुतस्तत्कुलपतयः पुरुषा भद्राश्ववर्षे साक्षात् भगवतो वासुदेवस्य प्रियां तनुं धर्ममयीं हयशीर्षा विदानां परमेण समाधिना सन्निधाप्य इदम् अभिगृह्णन्त उपधावन्ति। भद्रश्रवस ऊचुः। ओम नमो भगवते धर्मायात्मविशोधनाय नम इति। अहो विचित्रं भगवद्विचेष्टितं घ्नन्तं जनोऽयं हिमिसन्न पश्यति। ध्यायन्न सद्यर्हि विकर्म सेवितुं निर्हृत्य पुत्रं पितरं जिजीविषति। वदन्ति विश्वं कवयस्मनस्वरं पश्यन्ति चाध्यात्मविदो विपश्चितः। तथापि मुह्यन्ति तवाजमायया सुविस्मितं कृत्यमजं नतोऽस्मितं। विश्वोद्भवस्थाननिरोधकर्म ते ह्यकर्तुरङ्गीकृतमप्यपावृतः। युक्तं न चित्रं त्वयि कार्यकारणे सर्वात्मनि व्यतिरिक्ते च वस्तुतः। वेदान् युगान्ते तमसा तिरस्कृतान् रसातलाद्यो नृतुरङ्गविग्रहः। प्रत्याददे वै कवयेऽभियाचते तस्मै नमस्ते वितथे हिताय इति। हरिवर्षे चापि भगवान् नरहरिरूपेण आस्ते तद्रूपग्रहणनिमित्तमुत्तरत्र विधास्ये। तद्दैतं रूपं महापुरुषगुणभाजनो महाभागवतो दैत्यदानवकुलतीर्थीकरणशीलाचरितः प्रह्लादः अव्यवधान अनन्यभक्तियोगेन सह तद्वर्षपुरुषैः उपास्ते इदं चोदाहरति। ओम नमो भगवते नरसिंहाय। नमस्तेजस्तेजसे आविराविर्भव वज्रनख वज्रदंष्ट्र कर्माशयान् रन्धय रन्धय तमो ग्रस ग्रस ओम स्वाहा। अभयमभयमात्मनि भूयिष्ठाम् ओम श्रौम। स्वस्त्यस्तु विश्वस्य खलः प्रसीदतां ध्यायन्तु भूतानि शिवं मिथो धिया। मनश्च भद्रं भजता दधोक्ष्यजे आवेश्यतां नो मतिरप्यहैतुकी। मागारदारात्मजवित्तबन्धुषु सङ्गो यदि स्यात् भगवत्प्रियेषु नः। यः प्राणवृत्त्या परितुष्ट आत्मवान् सिद्ध्यत्यदूरान्न तथेन्द्रियप्रियः। यत् सङ्गलब्धं निजवीर्यवैभवं तीर्थं मुहुः संस्पृशतां हि मानसम्। हरत्यजोऽन्तः श्रुतिभिर्गतोऽङ्गजं को वै न सेवेत मुकुन्दविक्रमम्। यस्यास्ति भक्तिर्भगवत्यकिञ्चना सर्वैर्गुणैस्तत्र समासते सुराः। हरावभक्तस्य कुतो महद्गुणा मनोरथेन सति धावतो बहिः। हरिर्हि साक्षात् भगवान् शरीरिणाम् आत्मा जसाणामिव तोयमीप्सितम्।
हित्वा महांस्तं यदि सज्जते गृहे तदा महत्त्वं वयसा दम्पतीनां तस्माद्रजो रागविषादमन्यो मानस्पृहा भयदैन्याधिमूलम् हित्वा गृहं संसृतिचक्रबालं नृसिंहपादं भजता कुतो भयम् इति। केतुमालेऽपि भगवान् कामदेवस्वरूपेण लक्ष्म्याः प्रियचिकीर्षया प्रजापतेर्दुहित्रीणां पुत्राणां तद्वर्षपतीनां पुरुषायुषा होरात्रपरिसङ्ख्यानानां यासां गर्भा महापुरुषमहास्त्रतेजसोद्विजितमनसां विध्वस्ताभ्यसवः संवत्सरान्ते विनिपतन्ति। अतीव सुललितगतिविलासविलसितरुचिरहासलेशावलोकलीलया किञ्चित् उत्तम्बितसुन्दरभ्रूमण्डलसुभगवदनारविन्दश्रिया रमां रमयन् इन्द्रियाणि रमयते। तद्भगवतो मायामयं रूपं परमसमाधियोगेन रमादेवी संवत्सरस्य रात्रिषु प्रजापतेर्दुहितृभिरुपेतासु च तद्भर्तृभिः उपास्ते इदं चोदाहरति। ॐ ह्रां ह्रीं ह्रूं ॐ नमो भगवते ऋषिकेशाय सर्वगुणविशेषैर्विलक्षितात्मने आकूतीनां चित्तीनां चेतसां विशेषाणां चाधिपतये षोडशकलाय छन्दोमयाय अन्नमयाय अमृतमयाय सर्वमयाय सहसे ओजसे बलाय कान्ताय कामाय नमस्ते उभयत्र भूयात्। स्त्रियो व्रतैस्त्वा ऋषिकेश्वरं स्वतो ह्याराध्य लोके पतिमाशासतेऽन्यं तासां न ते वै परिपान्त्यपत्यं प्रियं धनायुंसि यतो स्वतन्त्राः स वै पतिः स्यादकुतो भयस्वयं समन्ततः पाति भयातुरं जनं स एक एवेतरथा मिथो भयं नैवात्मलाभादधिमन्यते परम्। या तस्य ते पादसरोरुहारहणं निकामयेत् साखिलकामलम्पटा तदेव राशीप्सितमीप्सितोर्चितो यद्भग्नयाचिया भगवन् प्रतप्यते। मत्प्राप्तये जेषसुरासुरादयस्तप्यन्त उग्रं तप ऐन्द्रिये धियः ऋते भवत्पादपरायणान्न मां विन्दन्त्यहं त्वद्हृदयायतो जित सत्वं ममाप्यच्युतशीर्ष्णिवन्दितं कराम्बुजं यत्त्वदधायि सात्वतां बिभर्षि मां लक्ष्मवरेण्यमायया कैश्वरस्येहितमोहितुं विभुः इति। रम्यके च भगवतः प्रियतमं मात्स्यम् अवताररूपं तद्वर्षपुरुषस्य मनोः प्राक् प्रदर्शितं स इदानीमपि महता भक्तियोगेन आराधयति इदं चोदाहरति। ॐ नमो भगवते मुख्यतमाय नमः सत्त्वाय प्राणाय ओजसे सहसे बलाय महामत्स्याय नमः इति। अन्तर्बहिश्चाखिललोकपालकैरदृष्टरूपो विचरस्युरुस्वनः स ईश्वरस्त्वं य इदं वसे नयन्नाम्ना यथा दारुमयीं नरस्त्रियं यं लोकपालाः किल मत्सरज्वरा हित्वा यतन्तोऽपि पृथक् समेत्य च पातुं न शेकुर्द्विपदश्चतुष्पदः सरीसृपं स्थाणु यदत्र दृश्यते भवान् युगान्तार्णव ऊर्मिमालिनी क्षोणीमिमामोषधिभिरुधां निधिं मया सहोरुक्रमतेज ओजसा तस्मै जगत्प्राणगणात्मने नमः इति। हिरण्मयेऽपि भगवान् निवसति कूर्मतनुं बिभ्राणस्तस्य तत्प्रियतमां तनुम् अर्यमा सह वर्षपुरुषैः पितृगणाधिपतिः उपधावति मन्त्रमिमं चानुजपति। ॐ नमो भगवते अकूपाराय सर्वसत्त्वगुणविशेषणाय अनुपलक्षितस्थानाय नमो वर्ष्मणे नमो भूम्ने नमो नमोवस्थानाय नमस्ते। यद्रूपमेतन्निजमाययार्पितम् अर्थस्वरूपं बहुरूपरूपितं संख्या न यस्यास्त्ययथोपलम्बनात् तस्मै नमस्ते व्यपदेशरूपिणे। जरायुजं स्वेदजमण्डजोद्भिदं चराचरं देवर्षि पितृभूतमैन्द्रियं
द्यौखं क्षितिशैलसरित्समुद्र द्वीपग्रहर्क्षेत्यभिधेय एकः यस्मिन्न सङ्ख्येयविशेषनाम रूपाकृतौ कविभिः कल्पितेयम् सङ्ख्यायया तत्त्वदृशापनीयते तस्मै नमः साङ्ख्यनिदर्शनाय ते इति। उत्तरेषु च कुरुषु भगवान् यज्ञपुरुषः कृतवराहरूपास्ते तं तु देवी हैषा भूः सह कुरुभिः अस्खलितभक्तियोगेन उपधावति इमां च परमाम् उपनिषदम् आवर्तयति। ॐ नमो भगवते मन्त्रतत्त्वलिङ्गाय यज्ञक्रतवे महाध्वरावयवाय महापुरुषाय नमः कर्मशुक्लाय त्रियुगाय नमस्ते। यस्य स्वरूपं कवयो विपश्चितो गुणेषु दारुष्विव जातवेदसं मथ्नन्ति मथना मनसा दिदृक्षवो गूढं क्रियार्थैर्नम ईरितात्मने द्रव्यक्रियाहेत्वयनेशकर्तृभिर्माया गुणैर्वस्तुनिरीक्षितात्मने अन्वीक्षयाङ्गातिशयात्मबुद्धिभिर्निरस्तमायाकृतये नमो नमः। करोति विश्वस्थितिसंयमोदयं यस्येप्सितं नेप्सितमीक्षितुर्गुणैः माया यथा यो भ्रमते तदाश्रयं ग्राह्णो नमस्ते गुणकर्मसाक्षिणे प्रमथ्यदैत्यं प्रतिवारणं हृदे यो मां रसाया जगदादिसूकरः कृत्वाग्रदंष्ट्रे निरगाद् उदन्वतः क्रीडन्निवेभः प्रणतास्मि तं विभुम् इति। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णनं नाम अष्टादशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ॐ नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओम नमो भगवते वासुदेवाय। अथ एकोनविंशोऽध्यायः। श्रीशुक उवाच किं पुरुषे वर्षे भगवन्तम् आदिपुरुषं लक्ष्मणाग्रजं सीताभिरामं रामं तच्चरणसन्निकर्षाभिरतः परमभागवतो हनुमान् सह किं पुरुषैः अविरतभक्तिः उपास्ते। आर्ष्टिशेणेन सह गन्धर्वैरनुगीयमानां परमकल्याणीं भर्तृभगवत्कथां समुपशृणोति स्वयं चेदं गायति। ॐ नमो भगवते उत्तमश्लोकाय नम आर्यलक्षणशीलव्रताय नम उपशिक्षितात्मन उपासितलोकाय नमः साधुवादनिकषणाय नमो ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नम इति। यत्तद्विशुद्धानुभवमात्रमेकं स्वतेजसा ध्वस्तगुणव्यवस्थम् प्रत्यकप्रशान्तं सुधियोपलम्बनं ह्यनामरूपं निरहं प्रपद्ये। मर्त्यावतारस्त्विह मर्त्यशिक्षणं रक्षो बधायैव न केवलं विभोः। कुतोऽन्यथा स्याद्रमतः स्वात्मनः सीताकृतानि व्यसनानीश्वरस्य। न वै स आत्मात्मवतां सुरेत्तमः सक्तस्त्रिलोक्यां भगवान् वासुदेवः।
न स्त्रीकृतं कस्मलमश्नुबीत न लक्ष्मणं चापि विहातुमर्हति न जन्मनूनं महतो न सौभगं न वाङ् न बुद्धिर्नाकृतिस्तोषहेतुः तैर्यद्विसृष्टा नपि नो बनौकसश्चकार सख्ये बत लक्ष्मणाग्रजः सुरो वाप्यथवा नरो नरः सर्वात्मना यः सुकृतज्ञमुत्तमं भजेत रामं मनुजाकृतिं हरिं य उत्तरा न नयत् कोसलान् दिवम् इति। भारतेऽपि वर्षे भगवान् नरनारायणाख्य आकल्पान्तमुपचित धर्मज्ञानवैराग्यैश्वर्योपशमो परमात्मोपलम्बनम् अनुग्रहाय आत्मवताम् अनुकम्पया तपो व्यक्तगतिश्चरति तं भगवान् नारदो वर्णाश्रमवतीभिर्भारतीभिः प्रजाभिर्भगवत्प्रोक्ताभ्यां साङ्ख्ययोगाभ्यां भगवत् अनुभावोपवर्णनं सावर्णैरुपदेक्ष्यमाणः परमभक्तिभावेन उपसरति इदं चाभिगृणाति। ॐ नमो भगवते उपशमशीलाय उपरतानात्म्याय नमो किञ्चनवित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मारामाधिपतये नमो नम इति। गायति चेदं कर्तास्य सर्गादिषु यो न बध्यते न हन्यते देहगतोऽपि दैहिकैः द्रष्टुर्न दृग्यस्य गुणैर्विदुष्यते तस्मै नमो सक्तविविक्तसाक्षिणे इदं हि योगेश्वरयोगनैपुणं हिरण्यगर्भो भगवान् जगादयत् यदन्तकाले त्वयि निर्गुणे मनोभक्त्या दधीतोज्झितदुष्कलेबरः यथैहिकामुष्मिककामलं पटः सुतेषु दारेषु धनेषु चिन्तयन् सङ्केतविद्वान् कुकलेबरात्ययाद् यस्तस्य यत्नः श्रम एव केवलम् तन्नः प्रभो त्वं कुकलेबरार्पितां त्वन्माययाहं ममतामधोक्षज विन्द्याम एन सुवयं सुदुर्भिदां विधेहि योगं त्वयि नः स्वभावम् इति। भारतेऽप्यस्मिन् वर्षे सरिच्छैलाः सन्ति बहवो मलयो मङ्गलप्रस्थो मैनाकस्त्रिकूट ऋषभकूटकः कोल्लकः सह्यो देवगिरिर्ऋष्यमूकः श्रीशैलो वेङ्कटो महेन्द्रो बारिधारो विन्ध्य सुक्तिमान् ऋक्षगिरिः पारियात्रो द्रोणश्चित्रकूटो गोवर्धनो रैवतकः ककुभो नीलो गोकामुख इन्द्रकीलः कामगिरिः इति चान्ये च शतसहस्रशः शैलाः तेषां नितम्बप्रभवा नदा नद्यश्च सन्ति असङ्ख्याताः एतासाम् अपो भारत्यः प्रजा नामभिरेव पुनन्तीनाम् आत्मना चोपस्पृशन्ति चन्द्रवसा ताम्रपर्णी अवटोदा कृतमाला वैहायसी कावेरी वेणी पयस्विनी शर्करावर्ता तुंगभद्रा कृष्णा वेण्या भीमरथी गोदावरी निर्विन्ध्या पयोष्णी तापी रेवा सुरसा नर्मदा चर्वण्वती सिन्धुरन्धः सोणश्च नदौ महानदी वेदस्मृतिर्ऋषिकुल्या त्रिशामा कौशिकी मन्दाकिनी यमुना सरस्वती दृषद्वती गोमती सरयू रोदस्वती सप्तवती सुषोमा शतद्रुश्चन्द्रभागा मरुद्वृधा वितस्ता असिक्नी विश्वेति महानद्यः। अस्मिन्नेव वर्षे पुरुषैर्लब्धजन्मभिः शुक्ललोहितकृष्णवर्णेन स्वारब्धेन कर्मणा दिव्यमानुषनारकगतयो बह्व्या आत्मना आनुपूर्व्येण सर्वा ह्येव सर्वेषां विधीयन्ते यथा वर्णविधानम् अपवर्गश्चापि भवति। योऽसौ भगवती सर्वभूतात्मनि अनात्मे निरुक्ते निलयने परमात्मनि वासुदेवे अनन्यनिमित्तभक्तियोगलक्षणो नानागतिनिमित्ता विद्याग्रन्थिरन्दनद्वारेण यदा हि महापुरुषपुरुषप्रसङ्गः एतदेव हि देवा गायन्ति। अहो अमीषां किमकारिशोभनं प्रसन्न येषां स्विदुता स्वयं हरिः यैर्जन्मलब्धं ऋषुभारताजिरे मुकुन्दसेवौपैकं स्पृहाहिनः किं दुष्करैर्नः क्रतुभिस्तपोव्रतैर्दानादिभिर्वाद्युजयेन फल्गुना न यत्र नारायणपादपङ्कजस्मृतिः प्रमुष्टातिशयेन्द्रियोत्सवात्
कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभूजयो वरम् क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयान्त्यभयं पदं हरेः न यत्र वैकुण्ठकथा सुधापगा न साधवो भागवतास्तदाश्रयाः न यत्र यज्ञे समखा महोत्सवाः सुरेशलोकोऽपि न वै ससेव्यताम् प्राप्ता नृजातिं त्विह ये च जन्तवो ज्ञानक्रियाद्रव्यकलापसंभृताम् न वै यतेरन्न पुनर्भवायते भूयो बनौका इव यान्ति बन्धनम् यैः श्रद्धया बर्हिषि भागसो हविर्निरुक्तमिष्टं विधिमन्त्रवस्तुतः एकः पृथङ् नामभिराहुतो मुदा गृह्णाति पूर्णस्वयमाशिषां प्रभुः सत्यं दिसत्यर्थितमर्थितो नृणां नैवार्थदो यत् पुनरर्थिता यतः स्वयं विधत्ते भजतामनिच्छताम् इच्छापिधानं निजपादपल्लवम् यद्यत्र न स्वर्गसुखावशेषितं स्विष्टस्य सूक्तस्य कृतस्य शोभनं तेन जनाभे स्मृतिमज्जन्मनः स्यात् वर्षे हरिर्यद्भजतां संतनोति। श्रीशुक उवाच जम्बूद्वीपस्य च राजन् उपद्वीपान् अष्टौ हैक उपदिशन्ति सगरात्मजैः अश्वान्वेषण इमां महीं परितो निखनद्भिः उपकल्पितान् तद्यथा स्वर्णप्रस्थश्चन्द्रशुक्ल आवर्तनो रमणको मन्दरहरिणः पाञ्चजन्यः सिंहलो लङ्केति एवं तव भारतोत्तम जम्बूद्वीपवर्षविभागो यथोपदेशम् उपवर्णितम् इति। हरिः ओम तत्सत्। श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे जम्बूद्वीपवर्णनं नाम एकोनविंशोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव। अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति। श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव। ओं नमो भगवते वासुदेवाय। अथ विंशोऽध्यायः। श्रीशुक उवाच अतः परं प्लक्षादीनां प्रमाणलक्षणसंस्थानतो वर्षविभाग उपवर्ण्यते। जम्बूद्वीपोऽयं यावत् प्रमाणविस्तारस्तावता क्षारोदधिना परिवेष्टितो यथा मेरुर्जम्बुआख्येन लवणोदधिरपि ततो द्विगुणविशालेन प्लक्षाख्येन परिक्षिप्तो यथा परिखाबाह्योपवनेन। प्लक्षो जम्बूप्रमाणो द्वीपाख्याकरो हिरण्मय उत्थितो यत्राग्निरूपास्ते सप्तजिह्वस्तस्याधिपतिः प्रियव्रतात्मज इद्वजिह्वः स्वं द्वीपं सप्तवर्षाणि विभज्य सप्तवर्षनामभ्य आत्मजेभ्य आकलय्य स्वयम् आत्मयोगेन उपरराम। शिवं यवसं सुभद्रं शान्तं क्षेमम् अमृतम् अभयम् इति वर्षाणि तेषु गिरयो नद्यश्च सप्तैवाभिज्ञाताः। मणिकूटो वज्रकूट इन्द्रसेनो ज्योतिष्मान् सुपर्णो हिरण्यष्ठीवो मेघमाल इति सेतुशैलाः। अरुणा नृम्णा आङ्गिरसी सावित्री सुप्रभाता ऋतंभरा सत्यंभरा इति महानद्यः। यासां जलोपस्पर्शनविधूतरजस्तमसो हंसपतङ्गोर्ध्वायन सत्याङ्गसंज्ञाश्चत्वारो वर्णाः।
सहस्रायुषो विबुधोपमसन्दर्शनप्रजननाः स्वर्गद्वारं त्रय्या विद्यया भगवन्तं त्रयीमयं सूर्यम् आत्मानं यजन्ते। रत्नस्य विष्णोरूपं यत् सत्यस्यर्थस्य ब्रह्मणः अमृतस्य च मृत्योश्च सूर्यमात्मानमीमहीति। लक्षादिषु पंचसु पुरुषाणामायुरिन्द्रियमोजस्सहो बलं बुद्धिर्विक्रम इति च सर्वेषामौत्पत्तिकी सिद्धिर्विशेषेण वर्तते। लक्ष्यः स्वसमानेन इक्षुरसोदेन आवृतो यथा तथा द्वीपोऽपि साल्मलो द्विगुणविशालः समानेन सुरोदेनावृतः परिवृङ्क्ते। यत्र ह वै साल्मलीप्लक्षायाम यस्यां वाव किल निलयमाहुर्भगवतश्छन्दस्तुतः पतत्रिराजस्य सा द्वीपहूतये उपलक्ष्यते। तद्वीपाधिपतिः प्रियव्रतात्मजो यज्ञबाहुः स्वसुतेभ्यः सप्तभ्यस्तन्नामानि सप्तवर्षाणि व्यवजत् सुरोचनं सौमनस्यं रमणकं देववर्षं पारिभद्रम् आप्यायनम् अभिज्ञातमिति। तेषु वर्षाद्रयो नद्यश्च सप्तैवाभिज्ञाताः स्वरसः शतशृङ्गो वामदेवः कुन्दो मुकुन्दः पुष्पवर्षः सहस्रश्रुतिरिति। अनुमतिः सिनीबाली सरस्वती कुहू रजनी नंदा राकेति। तद्वर्षपुरुषाश्रुतधर वीर्यधर वसुन्धरे संधर संज्ञा भगवन्तं वेदमयं सोमम् आत्मानं वेदेन यजन्ते। स्वगोभिः पितृदेवेभ्यो विभजन् कृष्णशुक्लयोः प्रजानां सर्वासां राजान्धः सोमो न आस्त्विति। एवं सुरोदाद् बहिस्तद्विगुणः समानेनावृतो घृतोदेन यथा पूर्वः कुशद्वीपो यस्मिन् कुशस्तम्भो देवकृतस्तद्वीपाख्याकरो ज्वलनैवापरः स्वसस्परोचिषा दिशो विराजयते। तद्वीपपतिः प्रयव्रतो राजन् हिरण्यरेतो नाम स्वं द्वीपं सप्तभ्यः स्वपुत्रेभ्यो यथाभागं विभज्य स्वयं तपातिष्ठत। वसुदान दृढरुचि नाभिगुप्त स्तुत्यव्रत विविक्त वामदेवनामभ्यः। तेषां वर्षेषु सीमागिरयो नद्यश्चाभिज्ञाताः सप्तैव चक्रश्चतुःशृङ्गः कपिलश्चित्रकूटो देवानीक ऊर्ध्वरोम द्रविड इति रसकुल्या मधुकुल्या मित्रविन्दा श्रुतविन्दा देवगर्भा घृतच्युता मन्त्रमालेति। यासां पयोभिः कुशद्वीपौकसः कुशलकोविदाभियुक्तकुलकसंज्ञा भगवन्तं जातवेदस्वरूपिणं कर्मकौशलेन यजन्ते। परस्य ब्रह्मणः साक्षात् जातवेदोऽसि हव्यवाट्। देवानां पुरुषाङ्गानां यज्ञेन पुरुषं यजेति। तथा घृतोदात् बहिः क्रौञ्चद्वीपो द्विगुणः स्वमानेन क्षीरोदेन परितोपक्लृप्तो वृतो यथा कुशद्वीपो घृतोदेन यस्मिन् क्रौञ्चो नाम पर्वतराजो द्वीपनाम निर्वर्तक आस्ते। योऽसौ गुहप्रहरणोन्मथितनितम्बकुञ्जोऽपि क्षीरोदेनासिच्यमानो भगवता वरुणेन अभिगुप्तो विभयो बभूव। तस्मिन्नपि प्रयव्रतो घृतपृष्ठो नामाधिपतिः स्वे द्वीपे वर्षाणि सप्त विभज्य तेषु पुत्रनामसु सप्तरिक्तादान् वर्षपान्निवेश्य स्वयं भगवान् भगवतः परमकल्याणयशसा आत्मभूतस्य हरेश्चरणारविन्दमुपजगाम। आमो मधुरुहो मेघपृष्ठः सुधामा भ्राजिष्ठो लोहितार्णो वनस्पतिरिति घृतपृष्ठसुतास्तेषां वर्षगिरयः सप्तैव नद्यश्चाविख्याताः। शुक्लो वर्धमानो भोजन उपबर्हिणो नंदो नंदनः सर्वतोभद्र इति। अभया अमृतौघा आर्यका तीर्थवती वृत्तिरूपवती पवित्रवती शुक्लेति। यासामम्भः पवित्रममलमुपयुञ्जानाः पुरुषऋषभद्रविणदेवकसंज्ञा वर्षपुरुषा आपोमयं देवमवां पूर्णेनाञ्जलिना यजन्ते। आपः पुरुषवीर्यास्थ पुनन्तीर्भूर्भुवः शुभः तानः पुनीतामीवघ्निः स्पृशतामात्मना भुव इति। एवं पुरस्तात् क्षीरोदात् परित उपवेशितः शाकद्वीपो 32,00,000 समानेन च दधिमण्डोदेन परीतो यस्मिन् शाको नाम महीरुह स्वक्षेत्रव्यपदेशको यस्यः महासुरभिगन्धस्तं द्वीपम् अनुवासयति। तस्यापि प्रियव्रत एवाधिपतिर्नाम्ना मेधातिथिः सोऽपि विभज्य सप्तवर्षाणि पुत्रनामानि तेषु स्वात्मजान् पुरोजव मनोजव पवमान धूम्रानीक चित्ररेफ बहुरूप विश्वधार संज्ञान् निधाप्य अधिपतीन् स्वयं भगवती अनंत आवेशितमतिस्तपोवनं प्रविवेश।
एतेषां वर्षमर्यादा गिरयो नद्यश्च सप्त सप्तैव ईशान उरुशृङ्गो बलभद्रः शतकेसरः सहस्रस्रोतो देवपालो महानस इति अनघायुर्दा उभयस्पृष्टिरपराजिता पंचपदी सहस्रश्रुतिर्निजधृतिरिति तद्वर्षपुरुषा ऋतव्रत सत्यव्रत दानव्रतानुव्रतनामानो भगवन्तं वायुव्यात्मकं प्राणायामविधूतरजस्तमसः परमसमाधिना यजन्ते अन्तः प्रविश्य भूतानि यो बिभर्त्यात्मकेतुभिः अन्तर्यामीश्वरः साक्षात् पातु नो यद्वसे स्फुटम् एवमेव दधिमण्डोदात् परतः पुष्करद्वीपस्ततो द्विगुणायामः समन्तत उपकल्पितः समानेन स्वादूदकेन समुद्रेण बहिरावृतो यस्मिन् बृहत् पुष्करं ज्वलनशिखामलकनकपत्रायुतायुतं भगवतः कमलासनस्य अध्यासनं परिकल्पितम् तद्वीपमध्ये मानसोत्तरनामैक एवार्वाचीनपराचीनवर्षयोर्मर्यादा चलोयुतयोजनोच्छ्रायायामो यत्र तु चतस्रिषु दिक्षु चत्वारि पुराणि लोकपालानाम् इन्द्रादीनां यदुपरिष्टात् सूर्यरथस्य मेरुं परिभ्रमतः संवत्सरात्मकं चक्रं देवानाम् अहोरात्राभ्यां परिभ्रमति तद्वीपस्याप्यधिपतिः प्रियव्रतो वीतिहोत्रो नाम एतस्यात्मजौ रमणकधातकीनामानौ वर्षपति नियुज्य स स्वयं पूर्वजवद् भगवत्कर्मशील एवास्ते तद्वर्षपुरुषा भगवन्तं ब्रह्मरूपिणं सकर्मकेण कर्मणा आराधयन्ति इदं चोदाहरन्ति यत्तत्कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनोर्चयेत् एकान्तमद्वयं शान्तं तस्मै भगवते नम इति ऋषिरुवाच ततः परस्तात् लोकालोकनामाचलो लोकालोकयोरन्तराले परितः उपक्षिप्तः यावन्मानसोत्तरमेर्वोरन्तरं तावती भूमिः काञ्चनन्यादर्शतलोपमा यस्यां प्रहितः पदार्थो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृतासीत् लोकालोक इति समाख्या यदनेनाचलेन लोकालोकस्यान्तर्वर्तिनावस्थाप्यते स लोकत्रयान्ते परित ईश्वरेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणानां गवस्तयोर्वाचीनां स्त्रीन् लोकानाभितन्वाना न कदाचित् पराचीना भवितुमुत्सहन्ते तावत् उन्नहनायामः एतावान् लोकविन्यासो मानलक्षणसंस्थाभिर्विचिन्तितः कविभिः स तु 50 कोटिगणितस्य भूगोलस्य तुरीयभागोऽयं लोकालोकाचलः तदुपरिष्टात् चतस्रिषु आसासु आत्मयोनिना अखिलजगद्गुरुणा अधिनिवेशिता ये द्विरदपतय ऋषभः पुष्करचूडो वामनोपराजित इति सकललोकस्थितिहेतवः तेषां स्वविभूतीनां लोकपालानां च विविधवीर्योपबृंहणाय भगवान् परममहापुरुषो महाविभूतिपतिः अन्तर्यामी आत्मनो विशुद्धसत्त्वं धर्मज्ञानवैराग्यैश्वर्यादि अष्टमहासिद्ध्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षदप्रवरैः परिवारितो निजबरायुधोपशोभितैर्निजभुजदण्डैः सन्धारयमाणस्तस्मिन् गिरिवरे समन्तात् सकललोकस्वस्थय आस्ते आकल्पम् एवं वेषङ्गत एष भगवान् आत्मयोगमायया विरचितविविधलोकयात्रा गोपीथायेत्यर्थः योऽन्तर्विस्तार एतेन ह्यल्लोकपरिमाणं च व्याख्यातं यद्बहिर्लोकालोकाचलात् ततः परस्ताद् योगेश्वरगतिं विशुद्धाम् उदाहरन्ति अण्डमध्यगतः सूर्योऽद्यावा भूम्योर्यदन्तरं सूर्याण्डगोलयोर्मध्ये कोट्यः स्युः 25 मृतेण्ड एष एतस्मिन् यदभूत् ततो मार्तण्ड इति विपदेशः हिरण्यगर्भ इति यद् हिरण्याण्डसमुद्भवः सूर्येण हि विभज्यन्ते दिशा खं द्योर्महीभिधा स्वर्गापवर्गौ नरकारसौकांसि च सर्वशः देवतिर्यं मनुष्याणां सरीसृपसविरुधां सर्वजीवनिकायानां सूर्य आत्मा दृगीश्वरः देवतिर्यं मनुष्याणां सरीसृपसविरुधां सर्वजीवनिकायानां सूर्य आत्मा दृगीश्वरः हरिः ओम तत्सत् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे भुवनकोशवर्णने समुद्रवर्षसन्निवेशपरिमाणलक्षणो 20ोऽध्यायः श्रीबालकृष्णचरणार्पणमस्तु। ओं नमो भगवते वासुदेवाय। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः।
जय श्रीमन्नारायण।